ओम नमो भगवते वासुदेवाय अथ अष्टमोध्याय ब्राह्मण उवाच सुखमैन्द्रियकं राजन् स्वर्गे नरकैव च देहिनां यद् यथा दुःखं तस्मान्नेच्छेत् तद्बुध ग्रासं सुमृष्टं विरसं महान्तं श्लोकमेव वा यदृशैव पतितं ग्रसेदा जगरो क्रियः सहिताः निभूरिणि निराहारोऽनुपक्रमः यदि नूपनमेद् ग्रासो महाहिरिवद्दिष्टभोग ओजसहो बलयुतं बिभ्रद देहमकर्मकम् शयानो विदनिद्रस्य नेहतेन्द्रियवानपि मुनिः प्रसन्नगम्भीरो दुर्विगाह्यो दुरतयः अनन्तपारो ह्यक्ष्योभ्य स्तिमितोद इवाणवः समृद्धकामो हि नो वा नारायणपरो मुनिः नो सर्पेत न शुषेत सरिद्भिरिव सागरः दृष्ट्वा स्त्रियं देवमायं तद्भावै रजितेन्द्रियः प्रलोभितः पद अत्यन्धे तमस्यग्नौ पतङ्गवद् योषित हिरण्यभरणाम्बरादि द्रव्येषु माया रचितेषु मूढः प्रलोभितात्मा भोगबुद्ध्या पतङ्गवन्नश्यति नष्टदृष्टिः स्तोकं स्तोकं ग्रसेर्ग्रासं देहो वर्तितयावता गृहान् हिंसन्नति नातिष्ठेत् वृत्तिं माधुकरीं मुनिः अणुभ्यश्च महद्भ्यश्च शास्त्रेभ्य कुशलो नरः सर्वतः सारमा दद्यात् पुष्पेभ्य इव षट्पदः सायन्तनं स्वस्तनं वा न सङ्गृणीतवेक्षितं पाणिपात्रो दरामद्रो मक्षिकेव न सङ्ग्रहे सायन्तनं स्वस्तनं वा न सङ्गृणीतभिक्षुकः मक्षिका इव सङ्गृहणं सह तेन विनश्यति पदापि युवतीं भिक्षुर् न स्पृशेदारभिमपि स्पृशन् करिव बध्येत् करिण्या अङ्गसङ्गतः नाधिगच्छे स्त्रियं प्राज्ञः करिचिन्मृत्युमात्मनः बलाधिकैः सहन्येत गजैरन्यैर्गजो यथा न देयं नोपभोग्यं च लुब्धैर्यद् दुःखमनसञ्चितं भुङ्क्ते तदपि तच्चान्यो मधुहेवार्थ विन्मधो सुदुःखोपार्जितैर्वित्तैरासानां गृहाशिशः मधुहेवाग्रतो भुङ्क्ते यतिर्वै गृहमेधिनां ग्रामगीतं न शृणुयात् यतिर्वनचरः क्वचित् शिक्षेत हरिणात् बद्धान् मृगयोर्गीतमोहितात् नृत्यवादित्र गीतानि जुषन् ग्राम्याणि योषितान् आसां क्रीडनकोवश्य ऋषिशृङ्गो मृगेषुतः जिह्वयाति प्रमाथिन्या जनोर्वश विमोहितः मृत्युः मृषत्यसदबुद्धिर्मीनस्तु बलिशैर्यथा इन्द्रियाणि जयन्त्यासु निराहारा मनीषिणः वर्जयित्वा तु रसनं तन्निरन्नस्य वर्धते तावत् जितेन्द्रियो न स्यात् विजितानेन्द्रियः पुमान् न जयद् रसनं यावत् जितं सर्वं जिते रसे पिङ्गलानां वेश्यासीद् विदेहनगरे पुरा तस्यामे शिस्तं किञ्चित् निबोध निपनन्दन सा स्वैरिण्येकदा कान्तं सङ्केत उपनेष्यति अभूत्काले बहिर्द्वारि विवृतिरूपमुत्तमं मार्ग आगच्छतो वीक्ष्य पुरुषान् पुरुषर्षभ तान् शुल्कदान् वित्तवतः कान्तान् मेनेर्थका मुखा आगतेषु अपयातेषु सा सङ्केतोपजीवने जीविने अप्यन्यो वित्तवान् कोऽपि मां पश्यति भोरिदः एवं दुराशया ध्वस्त निद्राद्वार्य बलम्बति निर्गच्छन्ति प्रविशति निशीथं सम्पद्यत तस्या वित्ताशया शुष्यत् वक्त्राया दीनचेतसः निर्वेदः परमो जज्ञे चिन्ता हेतुः सुखावह तस्या निर्वीणचित्ताया गीतं शृणु यथा मम निर्वेद आशा पाशानां पुरुषस्य यथा ह्यसि न ह्यङ्गा जात निर्वेदो देहबन्धं जिहासति यथा विज्ञानरहितो मनुजो ममतां निर्प पिङ्गलो वाच अहो मे मोहवितिं पश्यता विजितात्मनः या कान्ता दशतः कामं कामयेन बालिशा सन्तं समीपे रमणं प्रतिप्रदं वित्तप्रदं नित्यमिमं विहाय अकामदं दुःखभयादिशोक मोहप्रदं तुच्छमहं भजे ज्ञा अहो मयात्मा परितापितो वृथा साङ्केत्यवृत्त्याति विगर्ह्य वार्तया स्त्रैणान् नराद् यार्थ त्रिशो नुशोच्यात् कृतेन चित्तं कृतेन वित्तं रतिमात्मनेच्छति यदस्थिभिर्निर्मितवंशवंश्य स्थूलं त्वचा रोमनखैः विनदं क्षरन्नवद्वारमगारमेतद् विण्मूत्रपूर्णं मदुपैति कान्या विदेहानां पुरे ह्यस्मिन् नहमेकैव मूढधिः यान्यमिच्छन्त्यसत्यस्मा दात्मदात् काममच्युतात् सुहृत्प्रेष्ठतमो नाथ आत्मा चायं शरीरिणां तं विक्रियात्मनैवाहं रमे
अनेन यथा रमा कियत् प्रियन्ते व्यभजन् कामाये कामदा नरः आद्यन्तवन्तो भार्याय देवा वा कालविद्रुतः नूनं मे भगवान् प्रीतो विष्णुः केनापि कर्मणा निर्वेद्वयं दुराशाय यन्मे जातः सुखावह मैवं शूर्मन्दभाग्याय क्लेशा निर्वेदहेतवः यो येनानुबन्धं निर्हृत्य पुरुषः सममृच्छते तेनोपकृतमादाय शिरसा ग्रामे सङ्गता गतः त्यक्त्वा दुराशाः शरणं व्रजामि तमधीश्वरं सन्तुष्टा श्रद्धधत्ते तद् यथा लाभेन जीवते विहराम्य मुनैवाह मात्मना रमणे न वै संसारकूपे पतितं विषयैर्मुषिते क्षणं ग्रस्तं कालाहीनात्मानं कोऽन्यस्त्रातु मधीश्वरः आत्मबह्यात्मनो गोप्ता निर्विद्येत यदाखिलात् अप्रमत्त इदं पश्यत् ग्रस्तं कालाहीना जगत् ब्राह्मणो वाचो एवं व्यवसिता मतिर्दुरासां कान्ततर सजां छित्तोपशममास्थाय शयामुपविवेशसा आशा हि परमं दुःखं नैराश्यं परमं सुखं यथा संच्छिद्य कान्तासां सुखं सुस्वाप पिङ्गला इति श्रीमद्वाद महाप्राणी पारमहंसं एकादशस्कन्धे अष्टमोऽध्यायः श्रीहरये नमः श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव जिह्वे विवस्वामित्मेत देव गोविन्द दामोदर माधवेति।